नियतिकृत नियम रहिताम ह्लादैकमयीम अनन्य परतंत्राम नवरस रुचिराम निर्मिति मा दधति भारती कवेर्जयति। पूर्वं विभावनालंकारः प्रतिपादितः। अद्य अलंकारद्वयं विचारणीयं वर्तते। विशेषोक्तिः यथासंख्यं च। तत्र विशेषोक्तेः लक्षणं वर्तते विशेषोक्तिरखण्डेषु कारणेषु फलावचः। फलस्य अवचः अवचनं विशेषोक्तिः उच्यते। कदा फलस्य अवचनं तर्हि उच्यते कारणेषु सत्स्वपि। कारणेषु विद्यमानेषु अपि तत्फलस्य अवचनं तत्कार्यस्य अवचनं विशेषोक्तिः भवति। तत्र कारणेषु इत्यस्य विशेषणं वर्तते अखण्डेषु। अखण्डेषु इति पदस्य व्याख्यानं वृत्तौ कृतं मिलितेषु। एकं कार्यं प्रति यत्र मिलितानि अनेकानि कारणानि भवन्ति, तथापि तत्कारणप्रयुक्तं कार्यं तत्र न वर्ण्यते। अत्र सूत्रे लिंगवचनम् अतन्त्रम् इति सिद्धान्तेन अखण्डेषु इति वचनं बहुवचनं अविवक्षितं वर्तते। तेन एकं कार्यं प्रति एकस्यापि द्वयोः वापि कारणस्य कारणयोः वा सत्त्वे यत्र तत्फलस्य अवचनं तत्र विशेषोक्तिः अलंकारः भवति। अस्य अलंकारस्य नाम वर्तते विशेषोक्तिः। अयं शब्दः योगरूढः। विशेषस्य उक्तिः विशेषोक्तिः अथवा विशेषस्य उक्तिः प्रतिपादनं व्यंजनया बोधनं यत्र अलंकारे भवति सोऽलंकारः विशेषोक्तिः इति व्यधिकरण बहुव्रीहिः। अस्मिन् अलंकारे कारणसत्त्वेपि यः कार्याभावः वर्ण्यते तत्र कार्याभावस्य कश्चित् कारणविशेषः अवश्यम् एव भवति। किन्तु सकारणविशेषः अत्र सकारणविशेषः प्रतीयते बोध्यते। सकारणविशेषः क्वचन वाच्यः भवति, क्वचन च सकारणविशेषः
प्रतीयमानः भवति, व्यङ्ग्यः भवति। एवं कार्याभावः यः भवति तत्र कश्चन कारणविशेषः अस्ति, तत्कारणवशात् कार्याभावः न भवति। अन्यानि कारणानि तु तत्र भवन्ति, किन्तु कस्यचन कारणविशेषस्य सत्वात् न तत्र कार्योत्पत्तिः वर्ण्यते। मिलितेषु अपि कारणेषु कार्यस्य अकथनं विशेषोक्तिः अस्ति। अत्र फलशब्दस्य व्याख्यानं कार्यशब्देन वृत्तौ कृतम्। अत्र कार्यस्य अभावः यः वर्ण्यते तत् कार्याभावस्य यत् निमित्तं भवति, यत् कारणं भवति, तत् कारणं कुत्रचित् अनुक्तं भवति, प्रतीयमानं भवति। कुत्रचित् कार्याभावस्य तत् कारणं उक्तं भवति, शब्देन अभिधया प्रतिपादितं भवति। कुत्रचित् कार्याभावस्य सकारणविशेषः भवति अवश्यं, किन्तु कारणविशेषः निमित्तविशेषः सः कः वर्तते इति विशिष्य वक्तुं विचारयितुं न शक्यते। एवं कार्याभावस्य यत् निमित्तं तत् क्वचित् अनुक्तं भवति, क्वचित् उक्तं भवति, क्वचित् अचिन्त्यं च भवति। विचारे कृतेपि निमित्त विशेषः तत्र न निर्णीयते। एतस्मात् कारणात् एषा विशेषोक्तिः त्रिधा भवति, अनुक्त निमित्ता, उक्त निमित्ता, अचिन्त्य निमित्ता च। अनुक्तं भवति निमित्तं कारणाभावस्य निमित्तं यस्यां सा अनुक्त निमित्ता, कारणाभावस्य निमित्तं उक्तं भवति यस्यां सा उक्त निमित्ता। यत्र कारणाभावस्य निमित्तं अचिन्त्यं भवति सा विशेषोक्तिः अचिन्त्य निमित्ता वर्तते। अत्र एवं अनुक्त निमित्तत्वेन, उक्त निमित्तत्वेन, अचिन्त्य निमित्तत्वेन च विशेषोक्तेः त्रैविध्यम्। क्रमेण सा विशेषोक्तिः उदाह्रियते। क्रमेण उदाहरणं तत्र अनुक्त निमित्तायाः विशेषोक्तेः उदाहरणं वर्तते इदं पद्यम्। निद्रा निवृत्तौ उदितेद्युरत्ने सखी जने द्वारपदं पराप्ते श्लथीकृता श्लेषरसे भुजंगे चचालनालिंगनतोंगना सा। अत्र कस्याश्चित्
अंगनायाः सुंदर्याः किंतु असत्याः व्यभिचारिण्याः नायिकायाः वर्णनं वर्तते। अत्र व्याख्याने उपपति शब्दः प्रयुक्तः वर्तते, अतः प्रतीयते अत्र असत्याः वर्णनम् अस्ति। किंतु यदि व्याख्यानं नावलोक्यते तर्हि कस्याश्चन स्वकीयायाः अपि नायिकायाः नवबध्वाः नवोढायाः अपि वर्णनं भवितुम् अर्हति। प्रसंगः यः कश्चिदपि भवेत्, किंतु अर्थः वर्तते सा अंगना आलिंगनतः न चचाल। सा अंगना स्वकीयं कांतं आलिंगति स्म, किंतु आलिंगनात् सा न निवृत्ता। कांतं आलिंगति एव, यद्यपि आलिंगन निमित्तस्य आलिंगन निवृत्तेः कारणानि सन्ति। यदि निद्रायां निमग्ना सा भवेत्, प्रियं आलिंग्य शयिता सा भवेत्, तदा तु भवितुम् अर्हति निद्रायां वर्तते, अतः आलिंगनतः सा निवृत्ता न भवति। किंतु तथा नास्ति। निद्रा निवृत्तौ अपि नायिका निद्रिता नास्ति, तन्निद्रायाः निवृत्ति ही जाता। तर्हि यदि निद्रा निवृत्ति ही जाता तदा आलिंगनात् निवृत्ति भवेदेव, किंतु न भवति। किं पुनः निद्रा निवृत्ति अपि जाता। द्युरत्नम, दिवः रत्नम यत् वर्तते सूर्यः, तस्मिन् उदिते सत्यपि सूर्योदयः अपि जातः। अतः सूर्योदये आलिंगनम धर्मशास्त्र विरुद्धम, तो सूर्योदये जातेपि आलिंगना तस्याः निवृत्तिः नास्ति। सूर्योदय रूपं कारणं वर्तते, निद्रा निवृत्ति रूपम् अपि कारणं वर्तते। किं बहुना सखी जनः यः वर्तते, सखी समूहः, सोऽपि कौतुकागारस्य द्वारं प्राप्तः वर्तते। सखी जनः अपि कलकलं करोति, द्वारम् आगतः वर्तते, तो सखी जने द्वारपदं द्वारस्थानं प्राप्ते सति। एवं भुजंगे, अत्र भुजंग पदं यत् वर्तते तद्वसादेव टीकाकाराः उपपति पदं प्रयुक्तवन्तः। भुजंगः ही एकः नायकः अत्र बिटः स उच्यते। स संभोगहीन संपत् भवति, संभोगे एव सर्वं पैतृकं धनं नाशयति। भुजंग पदं यत्र प्रयुक्तम्, अतः असत्याः वर्णनम् इति व्याख्यातम्। तर्हि भुजंगे बिटे उपपतौ श्लेषरसे जह उपपतिः वर्तते, स उपपतिः
आश्लेषे स्वकीयं रसं शिथिलीकृतवान् पतिः न आलिंगति। पत्युः आश्लेषरसः आश्लेषे यः आनन्दः स श्लथीकृतः। तस्लथीकृतः शिथिलीकृतः आश्लेषरसः आलिंगनरसः येन सः यः भुजंगः वर्तते सोऽपि तां नायिकाम् आलिंगितुं न इच्छति। तथापि सा नायिका तस्य भुजंगस्य आलिंगनात् न निवर्तते। अपरमपि व्याख्यानं भुजंगः विटः उपपतिः वर्तते तेन तथा दृढ़ं एषा नायिका भुक्ता येन नायिकायाः अपि आश्लेषे यः वर्तते रसः सोऽपि श्लथीकृतः अस्ति। अर्थात नायिका संतुष्टा वर्तते। एवं सत्यपि सा आलिंगनतः न चचाल। अत्र आलिंगन निवृत्तिः वर्तते कार्यम्। तत्र कारणानि इमानि सन्ति। निद्रा निवृत्तिः, सूर्योदयः, सखीजनानां द्वारपदं प्राप्तिः येन लज्जा भवेत्, भुजंगेन आश्लेषरसस्य शिथिलीकरणम्। एतानि कारणानि यत्र सन्ति तो अखण्डेषु मिलितेषु कारणेषु सत्स्वपि आलिंगनाभावरूपः यः कार्यपदार्थः आलिंगनाभावरूपं कार्यम् अत्र नोक्तम्। अतः विशेषोक्तिः अलंकारः वर्तते। भुजंगः अयं वर्तते उपपतिः अस्ति तेन एषा नायिका निर्दयं भोक्ता निर्दयोपभोगः इति टीकाकाराः वदन्ति। अस्तु, अत्र आलिंगन निवृत्ति रूपस्य कार्यस्य यः अभावः वर्तते तस्य अभावस्य कारणं किमपि यत्र अस्ति। निद्रा निवृत्त्यादिषु सत्स्वपि नायिका आलिंगनात् न निवर्तते। तत्र किंचित निमित्तम् अस्ति। तत् निमित्तं किं वर्तते? तरागातिशयः। अनुरागातिशयः तं विटं प्रति तस्याः नायिकायाः अस्ति। यस्मात् कारणात् निद्रा निवृत्त्यादिषु कारणेषु सत्स्वपि आलिंगनात् नायिकायाः निवृत्तिः न जाता। एवं अत्र रागातिशय रूपः नायिकानिष्ठ रागस्य यः अतिशयः तद्रूपं कारणं निमित्तम् आलिंगन निवृत्तेः निमित्तम् अत्र अस्ति। आलिंगन निवृत्ति निष्ठा या कार्यता वर्तते तत्र कारणानि सन्ति किंतु आलिंगन प्रवृत्तिः एव भवति
तो आलिंगन निवृत्तेः अभावः यः वर्तते तदभावनिष्ठा कार्यता रागातिशयनिष्ठ कारणता निरूपिता वर्तते। रागातिशयेनैव सा आलिंगनात् न निवर्तते। एष रागातिशय रूपः निमित्त पदार्थः अनुक्तः अस्ति। अतः अनुक्त निमित्ता विशेषोक्तिः अत्र वर्तते। पुनः अग्रे उक्त निमित्ता विशेषोक्तिः अस्ति। कर्पूर इव दग्धोऽपि शक्तिमान् यो जने जने नमोस्त्वार्य वीर्याय तस्मै मकरकेतवे। तो तस्मै मकरकेतवे कामदेवाय नमः। यह हरेण तृतीय नेत्रानलेन कर्पूर इव दग्धः भस्मसात् कृतः, तथापि यह जने जने कामदेवः शक्तिमान वर्तते। अत्र शरीरदाहः जातः। तर्हि कामस्य शरीरदाहः यः वर्तते, तो शरीरदाहः कामनिष्ठ शक्तिध्वंसस्य कारणम् अस्ति। तो शरीरदाह रूपे कार्ये सत्यपि शरीरदाह रूपे कारणे सत्यपि अत्र शक्तिध्वंसरूपः कार्यपदार्थः शक्तिध्वंसरूपं कार्यम् अत्र न जातम्। शरीरदाहेपि कामे शक्तिमत्ता प्रतिपादिता। एवं कारणशत्वेपि शक्तिध्वंस रूप कार्यस्य अनुक्तिः अत्र वर्तते। अतः विशेषोक्तिः अस्ति। अन्यस्य साधारणस्य जनस्य यदा शरीरदाहः शरीरध्वंसः तदा तत्र शक्तिध्वंसः अपि भवति। शक्तेः अधिकरणस्य शरीरस्य नाशे शक्तिध्वंसः उचितः एव, किंतु न जातः। तर्हि शक्तिध्वंसाभावः यः वर्तते तस्य कारणं किम् अस्ति? एवं क्वचिदपि न भवति यत् कारणं विना किमपि कार्यं भवति अथवा कारणसत्त्वेपि कार्यं न भवति। तर्हि अत्र शक्तिध्वंसाभावः यः वर्तते तस्य कारणं वर्तते अवार्यवीर्यत्वम्। कामस्य हि शक्तिः शरीरे एव सन्निहिता नास्ति, तदात्मनि सन्निहिता वर्तते। अवार्यवीर्यत्वम् अस्ति। न वार्यं वारयितुं योग्यं वीर्यं बलं यस्य स कामदेवः अवार्यवीर्यः। अवार्यवीर्य इति पदेन अवार्यवीर्यत्व रूपः हेतुः। अवार्यवीर्यत्व रूपं यत् निमित्तम् अस्ति तत् अवार्यवीर्यपदेन वाच्यम् अस्ति। अतः यत्र 'शक्तिध्वंसाभावरूप' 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 'शक्
कार्यस्य निमित्तं कामस्य अवार्यवीर्यत्वम् उक्तं वर्तते। साधारण प्राणिषु शरीरध्वंसे जाते शक्तिध्वंसः भवति, किन्तु एष नियमः कामदेवे न प्रवर्तते। शरीररहितोऽपि अयं प्रबलः वर्तते। इह अवार्यवीर्यत्वरूपं निमित्तम् उक्तम् अस्ति। अतः उक्त निमित्ता विशेषोक्तिः अस्ति। तृतीया अचिन्त्य निमित्ता उदाह्रियते। स एकस्त्रीणि जयति जगन्ति कुसुमायुधः। कुसुमानि पुष्पाणि आयुधानि यस्य स कुसुमायुधः कामदेवः। एकः एव वर्तते असहायः। एकः एव असहायः कामदेवः। तत्रापि कुसुमायुधः निःसारायुधः। एतादृशः योद्धा अस्ति कामः, यस्य शरीरमपि नास्ति, यस्य आयुधानि अपि कुसुमानि सन्ति, निःसाराणि सन्ति। तत्रापि स एकः वर्तते, असहायः वर्तते। तथापि त्रीणि जगन्ति, त्रीन् लोकान् जयति, अभिभवति। यद्यपि हरेण तस्य तनुः हृता, शरीरं हृतं, किन्तु बलं न हृतम्। तत्तनुं हरतापि तस्य कामस्य शरीरं दहतापि शम्भुना शिवेन बलं न हृतम्। अत्र शरीरहरणं कारणं वर्तते बलहरणस्य। तर्हि शम्भुना किं विचारितं यत् अस्य शरीरं तु हर्तव्यं, किन्तु बलं न हर्तव्यं। तो शरीर हरण रूपे कारणे सत्यपि बलहरण रूपं कार्यम् अत्र न कृतं, न जातम्। अतः कारणसत्त्वेपि कार्याभावस्य उक्तिः विशेषोक्तिः अत्र वर्तते। अत्र शरीरहरणेपि बलाहरणं न जातं, तर्हि बलहरणाभावः यः अस्ति तस्य निमित्तं किं वर्तते। कारणं विना किमपि कार्यं न भवति। तो यद्यपि शम्भुना शरीरं हृतं, किन्तु बलं न हृतं, तो बलहरणाभावे शम्भुना किं चिन्तितं। यदि कामः तस्य समाधिं भग्नवान्, तदा शरीरम एव कथं दग्धं, कामस्य बलम् अपि तत्र दहनीयम् आसीत्। किन्तु बलाहरणं न कृतं,
बलहरणाभावः जातः अस्य निमित्तं किं वर्तते शंभोः आत्मनि इति विशेषरूपेण चिन्तयितुं न शक्यते। सामान्य रूपेण चिन्तयितुं शक्यते इति स ईश्वरः। अतः ईश्वरः अन्यथा कर्तुम् अपि समर्थः। शरीराभावेपि बलवत्वं तत्र भवतु। तो विशेष कारण विशेषः बलहरणाभाव रूपं यत् कार्यं वर्तते तस्य कार्यस्य यत् कारणं वर्तते तत्कारणं विशेष रूपेण चिन्तनीयं विचारणीयं नास्ति। कुत्रचित् शास्त्रे लोके वा एतादृशं कारणं न उक्तं वर्तते यत् कस्मात् कारणात् शंभुना शरीरं हृत्वापि तस्य बलं न हृतम्। एवं ऐसा विशेषोक्तिः त्रिधा भवति। उक्त निमित्त अनुक्त निमित्ता उक्त निमित्ता एवं च अचिन्त्य निमित्ता। अत्र वामन मते विशेषोक्तिः प्रकारान्तरेण लक्षिता अस्ति, किन्तु मम्मटेन एवं विशेषोक्ति लक्षिता। वामनः कथयति यत् कस्मिंश्चित् पदार्थे एकस्य गुणस्य हानिः वक्तव्या, तदनन्तरं तस्य साम्यं वक्तव्यम्। तो एक गुण हानि कल्पनया साम्य दार्ढ्यं विशेषोक्तिः वर्तते। तस्य उदाहरणं दत्तं वर्तते। एकं गद्यम् अस्ति। द्यूतं हि नाम पुरुषस्य असिंहासनं राज्यम्। द्यूतं यत् वर्तते, द्यूतक्रीडा या वर्तते, सा तद्द्यूतं पुरुषस्य कृते राज्यं वर्तते। यः द्यूते प्रवर्तते स राज्यम् अधिष्ठितः अस्ति, राज्ये तिष्ठति। तो द्यूतं राज्यं वर्तते, किन्तु राज्यात् द्यूते ईषत् भेदः वर्तते। तत्र राज्ये सिंहासनं भवति, अत्र तु सिंहासनं न भवति। एवं राज्यम् अत्र उपमान पदार्थः वर्तते। तस्मिन् उपमान पदार्थे सिंहासनं भवति। राज्यस्य बहूनि अंगानि, बहवः गुणाः सन्ति। तत्र सिंहासनम् अपि एकम् अंगं वर्तते। तो उपमाने राज्ये सिंहासन रूप गुणस्य यत्र हानिः कल्पिता अस्ति, तादृशं राज्यं वर्तते द्यूतं यत्र सिंहासनं न भवति। शेषाः धर्माः राज्यनिष्ठाः सर्वे धर्माः द्यूते सन्ति सिंहासनं विहाय। अन्ये सर्वे धर्माः यत्र द्रष्टुं शक्यन्ते। तर्हि असिंहासनं राज्यम् अत्र उपमानत्वेन प्रयुक्तं वर्तते। तो एषापि विशेषोक्ति भवति यत्र उपमाने कस्यचित् एकस्य विशेष गुणस्य हानिः उच्यते, शेषैः गुणैः साधर्म्यं च
प्रतिपाद्यते। एषापि विशेषोक्तिः अस्ति, किन्तु टीकाकाराः वदन्ति एषा विशेषोक्तिः नास्ति। वस्तुतः एतत् वर्तते उत्प्रेक्षा एव। सिंहासना असिंहासनं राज्यम् उपमानं प्रसिद्धं नास्ति। उपमाने प्रसिद्धिः गुणः भवति। प्रसिद्धेन अप्रसिद्धस्य साम्यं वर्ण्यते। तर्हि यत्र द्यूतम् उपमेयं तु वर्तते, किन्तु सिंहासनाभावविशिष्टं राज्यं नास्ति। तो विशेषणाभावप्रयुक्तः अत्र राज्याभावः वस्तुतः बाह्ये जगति अस्ति। तो अप्रसिद्धोपमानस्थले तत्र उत्प्रेक्षा स्वीक्रियते कैश्चित् अधिकारूढ़ वैशिष्ट्य रूपकं स्वीक्रियते, किन्तु सा विशेषोक्तिः नास्ति। अतः मम्मटे न या उक्ता वर्तते विशेषोक्तिः, सा एव विशेषोक्तिः अस्ति। कारणाभाव कारणशत्वेपि कार्यस्य अकथनं, कारण सत्वेपि तत्कार्यस्य अकथनम् एव वर्तते विशेषोक्तिः इति मम्मटस्य तात्पर्यम् अस्ति। एवं त्रिविधः विशेषोक्त्यलङ्कारः विचारितः। तत्र अनुक्तनिमित्तायां विशेषोक्तौ निमित्तं तु भवति, किन्तु तत् निमित्तं शब्देन प्रतिपादितं न भवति, व्यञ्जनया ज्ञायते। तत्र निमित्तं व्यङ्ग्यं भवति। तत् निमित्तरूपं व्यङ्ग्यं चमत्कारी न भवति। अतः तत्स्थले गुणीभूत व्यङ्ग्यं कथंचित् वक्तुं शक्यते, न तु ध्वनिः। एवं अचिन्त्य निमित्ता स्थले निमित्तम् यद्यपि व्यङ्ग्यं भवति, किन्तु तत्र स्थैर्यं न भवति। किं निमित्तं वर्तते निश्चयः न भवति, संदिग्धं निमित्तं भवति। अतः तत्रापि ध्वनेः संभावना न भवति। यत्र तु उक्त निमित्ता भवति तत्र तु निमित्तम् उक्तम् एव। अतः तत्र ध्वनेः संभावना स्वप्नेपि नास्ति। एतौ द्वौ अलङ्कारौ विभावना विशेषोक्ति रूपौ क्वचित् स्फुटौ भवतः, क्वचित् अस्फुटौ भवतः। तो यत्र कारणाभावस्य प्रतिपादकः नयादि शब्दः प्रयुक्तः भवति, तत्र विभावना स्फुटा भवति। एवं कार्याभावस्य प्रतिपादकं नयादि रूपं न मा इत्यादि रूपं पदं यत्र भवति, तत्र विशेषोक्तिः स्फुटा भवति, स्पष्टा भवति। किन्तु यत्र अर्थतः प्रतीयते विभावना विशेषोक्ति वा, तत्र अनयोः अलङ्कारयोः अस्फुटत्वं भवति इति प्रथमोल्लासे यः कौमारहरः स एव वरः इत्यादौ प्रतिपादितं वर्तते। तदिह प्रसंगतः उक्तम् अत्र तु बहुवक्तव्यं भवति। एवं विशेषोक्त्यलङ्कारः यत्र प्रतिपादितः। अग्रे वर्तते यथा संख्यालङ्कारः। संख्यां यनतिक्रम्य यथा संख्यम, तो क्रमिकाणां
क्रमेण उद्दिष्टानां क्रमवतां पदार्थानां क्रमेणैव यः समन्वयः भवति सम्यक् अन्वयः सोऽन्वयः एव ससम्बन्धः एव यथा संख्यम उच्यते। यथा संख्यां मनतिक्रम्य यथा संख्यम अत्र पदार्थानतिवृत्तिरूपः यः यथा शब्दस्य अर्थः तस्मिन् अव्ययी भावः यथा शब्देन कृतः वर्तते। अभिप्रायः जातः उद्देशक्रमेण अर्थानां सम्बन्धः येन क्रमेण पदार्थानां उपदेशः भवति उद्देशः भवति तेनैव क्रमेण पदार्थान्तरेण या पदार्थान्तरैः समन्वयः यथा संख्यम उच्यते। तत्र उदाहरणं दत्तं यत्र कश्चन राजा स्तूयते एकस्त्रिधा वससि चेतसि चित्रमत्र देवद्विषां च विदुषां च मृगीदृशां च तापं च सम्मदरसं च रतिं च पुष्णं शौर्योस्मना च विनयेन च लीलया च। अत्र कश्चन चाटुकारः स्वाश्रयदातारं स्तौति, हे देव, हे राजन, एकः त्वं वससि निवससि निवासं करोसि, त्वम् एकः किन्तु त्रिधा वससि, प्रकारत्रयेन वससि, तव निवासः प्रकारत्रय विशिष्टः। तो एकः त्रिधा वससि अत्र चित्रं प्रतीयते, आश्चर्यं वर्तते। अत्र चित्रम् अस्ति, देव त्वम् एकः त्रिधा वससि। त्रिधा कथं वससि? तो चेतसि, मनसि, केषां केषां मनसि? तद्विषां चेतसि, शत्रूणां मनसि, विदुषां चेतसि, बुधानां पंडितानां चेतसि, एवं मृगीदृशां चेतसि। मृग्याः दृशौ इव दृशौ यस्याः यासां वा ताः मृगीदृशः तासां मृगनयनानां नायिकानां चेतसि। त्वम् एकः किन्तु शत्रुमनसि वससि, विद्वन्मनसि वससि, एवं च मृगनयनानां लावण्यवतीनां नायिकानां चेतसि वससि। किं किं कुर्वन्? तर्हि तापं च सम्मदरसं च रतिं च पुष्णन्। तापं पुष्णन्, ताप पोषण कर्तृत्वेन ताप वर्धकत्वेन त्वम् एकः किन्तु त्वयि संताप पोषकत्वं वर्तते। तो तापं पुष्णन्, कुत्र तापं पुष्णन्? तो द्विषां चेतसि तापं पुष्णन् त्वं वससि। एवं कथं तापं पुष्णासि? तत्शौर्योष्मणा, शौर्यम् एव वीर्यम् एव वीरता एव वर्तते उष्मा आतपः। तेन शौर्योष्मणा तापं पुष्णन् द्विषां चेतसि वससि। त्वं दिशां चेतसि
शौर्योस्मना तापम पुष्णन् वससि। एवं त्वं सम्मदरसम आनंदम प्रमद सम्मदो शब्दों हर्षार्थकौ तो सम्मदरसम आनंदरसम विदुषाम चेतसि विनयेन पुष्णन् वससि। त्वं विनयेन विदुषाम चेतसि विनयेन सम्मदरसम पुष्णन् निवससि। तव विनयं दृष्ट्वा सर्वे विद्वांसः प्रसीदन्ति एतादृशः पराक्रमशाली सन्नपि अयं राजा अस्मान् प्रति विनयेन आदरं प्रदर्शयति, अतः विनयेन रतिं पुष्णन्। विनय करणक रति पोषण कर्तृत्वं त्वयि वर्तते। यदा त्वं विद्वच्चेतसि निवससि। पुनः मृगीदृशां चेतसि रतिं पुष्णन् त्वं वससि। तत्र करणं भवति लीलया। लीला यः वर्तते, त्वदीयः यः विलासः वर्तते, लीलया रतिं पुष्णन् त्वं मृगीदृशां चेतसि वससि। एवं त्वयि शत्रु मनोरूपे धिकरणे शौर्योस्म कर्णकम यत् वर्तते तापकर्मकं पोषणं तत्कर्तृत्वं वर्तते। एवं च विद्वन्मनोरूपेऽधिकरणे विनयकरणकं एवं च सम्मदरसकर्मकं यत् पोषणं वर्तते तत्कर्तृत्वं त्वयि अस्ति। एवं च मृगी दृङ्मनोरूपेऽधिकरणे लीलाकरणकं रतिकर्मकं यत् वर्तते पोषणं तत्कर्तृत्वं त्वयि अस्ति। एवं त्रिधा त्वं वससि। एकः त्वं वर्तते किन्तु त्वयि प्रकाराः तत्तत्कर्तृत्वरूपाः त्रयः सन्ति। पोषणकर्तृभिन्नः त्वमसि एवं च कर्तृभिन्नः त्वं वर्तसे इति अस्य पद्यस्य अर्थः। अत्र पूर्वार्धे द्वितीय पादे द्विषां विदुषां मृगीदिशां दृशाम् एतेषां त्रयाणां पदार्थानाम् उद्देशः वर्तते। तत्र प्रथमा संख्या द्वित्सु, द्वितीया विद्वत्सु, तृतीया मृगदृक्षु अस्ति। पुनः अग्रे तापं सम्मदरसं रतिं, तो तापे कर्मभूते तापे प्रथमा संख्या सम्मद रूपे सम्मदरसे द्वितीया संख्या रतौ च तृतीया संख्या वर्तते। अतः प्रथम संख्यावान यह द्विट पदार्थः तस्य तापेन अन्वयः,
द्वितीय संख्यावान यह विद्वत् पदार्थः तस्य सम्मतरसेन अन्वयः एवं च मृगी दृक्कर्तृकः यह तृतीयः पदार्थः तस्य तृतीयेन पदार्थेन अन्वयः भवति। तो एवं कर्मत्वेन यत्र अन्वयः पार्ष्ठिकः भवति साक्षात् तु क्रियया एव भवति बससि इत्यनेनैव। पुनः शौर्योस्मना इति पदेन करणपदार्थः प्रथमः, करणपदार्थः विनयरूपः द्वितीयः, लीलारूपः करणपदार्थः तृतीयः। तर्हि एवं अत्र द्विषां विदुषां मृगीदृशाम् इति षष्ठ्यन्तपदबोध्यानां पदार्थानां तापं सम्मतरसं रतिम् इति द्वितीयान्तपदबोध्यानां पदार्थानां शौर्योस्मना विनयेन लीलया इति तृतीयान्तपदबोध्यानां पदार्थानां क्रमिकः अत्र अन्वयः भवति। अत्र योग्यता ज्ञानं यत् वर्तते तदेव क्रमिकान्वयस्य प्रयोजकम् अस्ति। यतो हि ताप शब्दस्य शौर्योस्म शब्दस्य च द्विभिः एव अन्वये योग्यता वर्तते। एवं योग्यता ज्ञानम् अत्र क्रमान्वयस्य नियामकः भवति इति केचन वदन्ति, अन्ये कथयन्ति। किन्तु अन्येषां मतं वर्तते यत् योग्यता ज्ञानं यदि क्रमान्वयस्य प्रयोजकं भवेत् तदा काव्ये एकः अक्रमत्वरूपः दोषः स्वीक्रियते। तस्य दोषस्य विषयः अपहृतः स्यात्। येन क्रमेण वक्तव्यं स क्रमः यदि उल्लङ्घ्यते तर्हि तत्र अक्रमत्वरूपः भग्नक्रम प्रक्रमत्वरूपः वा दोषः भवति। यथा केनचित् उच्यते कीर्ति प्रतापौ भातस्ते सूर्या चंद्रमसौ इव। हे राजन तव कीर्ति प्रतापौ सूर्या चंद्रमसौ इव भातः। तो कीर्ति प्रतापौ यत्र कीर्तेः अन्वय योग्यता चंद्रमसि वर्तते, प्रतापस्य अन्वय योग्यता सूर्ये वर्तते। तर्हि सूर्ये वर्तते किंतु पूर्वं कीर्ति प्रतापौ उक्तं तत्तेन क्रमेण एव वक्तव्यम् आसीत् चंद्र सूर्या विव इति, किंतु सूर्या चंद्रमसौ इव उक्तम्। तो यदि योग्यता ज्ञानम् एव क्रमान्वयस्य प्रयोजकं भवेत् तदा तु अत्रापि योग्यतया निष्कृष्य कीर्ति पदार्थस्य चंद्रमसा प्रताप शब्दस्य सूर्य पदार्थेन च सह समन्वयः संभवति। अतः योग्यता ज्ञानस्य क्रमान्वय नियामकत्वे अयं क्रमभंगः यः दोषः वर्तते तस्य विषयः अपहृतः भवति। अतः योग्यता ज्ञानं नास्ति क्रमान्वयस्य प्रयोजकम्। अतः इति विद्वांसः वदन्ति यत् समसंख्या ज्ञानम् एव क्रमान्वयस्य प्रयोजकं वर्तते।
लोके सिद्धं वर्तते तत्र यः प्रथमः पदार्थः तस्य प्रथमेनैव अग्रिमेन उद्दिष्टेन पदार्थेन अन्वयः कर्तव्यः। तो यत्र प्रथमत्वं तो प्रथमत्व रूपा या संख्या समाना वर्तते सा एव अन्वयस्य प्रयोजिका एवं या द्वित्व संख्या द्वितीयत्वं यत्र वर्तते द्वितीयत्वं वर्तते तृतीयत्वं वर्तते एवं ते वदन्ति यत् तत्र यथा संख्यान्वय बोधं प्रति यथा संख्य निर्दिष्ट पदार्थ ज्ञानम कारणम भवति एतद् भवतु अत्र बहु विचारणीयं भवति। इह काव्य प्रकाश कृता यथा संख्यस्य यत् उदाहरणं दत्तं तत्र येषां क्रमिकाणां पदार्थानां परस्परान्वयः अभिप्रेतः वर्तते ते सर्वे पदार्थाः व्यस्तपदेन बोधिताः सन्ति। सर्वाणि पदानि पृथक पृथक रूपेण बोधितानि सन्ति किन्तु अन्ये केचन आलंकारिकाः ये सन्ति ते समासेपि यथा संख्यालंकारं स्वीकुर्वन्ति यथा केनचित् उच्यते द्रुम पंकज विद्वांसः सर्वसंतोष पोषकाः। द्रुमः पंकजं विद्वांच एते सर्वेषां संतोषजनकाः भवन्ति संतोष पोषकाः भवन्ति और ते एते त्रयः द्रुमाः पंकजानि विद्वांसश्च मुधैव हन्त हन्यन्ते एते व्यर्थमेव हन्यन्ते कैः कुठार हिमदुर्जनैः। कुठारेण द्रुमः हन्यते हिमेन पंकजं हन्यते दुर्जनेन विद्वान् हन्यते। तो द्रुम पंकज विद्वांसः इत्यत्र इतरेतर द्वंद्व समासः पुनश्च कुठार द्रुम कुठार हिम दुर्जनैः अत्रापि द्वंद्व समासः। अत्र पूर्वं समस्तस्य पदार्थस्य समस्ते एव पदार्थे अन्वयः भवति किन्तु पश्चात् योग्यतया यथा संख्य ज्ञानात् वा पार्ष्ठिकः मानसः अन्वय बोधः भवति यत् द्रुमाः कुठारैः छिद्यन्ते पंकजानि हिमैः हन्यन्ते एवं च विद्वांसः दुर्जनैः हन्यन्ते। एवं समासेपि यथा संख्यालंकारः स्वीकृतः वर्तते तत्र क्रमान्वयः पार्ष्ठिकः भवति किन्तु एतादृशस्थले यथा संख्यालंकारः न संभवति। नागेश भट्टः रसगंगाधरस्य गुरुमर्म प्रकाशे वदति यदत्र पृथक पृथक अन्वय बोध तात्पर्येण समासः समीचीनः नास्ति। लोके
पृथक पृथक अन्वय बोधाय समासेन निर्देशः न कर्तव्यः एतादृशानां प्रयोगानाम् असाधुत्वं वर्तते। व्याकरणे तु यथासंख्यम् अनुदेशः समानाम् इति सूत्रं वर्तते। तद्बलात् लोमादि पामादि इत्यादिना शने लचः इति उक्तम वर्तते। लोमादि पामादि पिच्छादिभ्यः शने लचः कि लोमादिभिः तत्र श प्रत्ययः भवति, पामादिभिः न प्रत्ययः भवति, एवं च पिच्छादिभ्यः लच प्रत्ययः भवति। तो तत्र यथा संख्य सूत्र बलात् तथा बोधः जायते, किंतु लोके एतादृशः प्रयोगः पृथक पृथक अन्वय बोध तात्पर्येण प्रयोगः अनुचितः वर्तते। समुदायस्य समुदाये अन्वयेन यदि एतादृशः प्रयोगः विचारितः प्रयोगः यदि क्रियते तर्हि साधुत्वं भवति। किंतु अलंकार शास्त्रे लोक व्यवहारेपि पार्ष्ठिकः मानसबोधः यत्र समासेन निर्देशेपि क्रमेण भवति, अतः तत्रापि यथासंख्यम् अलंकारः स्वीकृतः वर्तते। पुनः यत्र एकः अन्यः प्रश्नः उत्थापितः भवति, क्रमान्वयः यः वर्तते, तो क्रमान्वये किमपि वैचित्र्यं नास्ति इति केचित् वदन्ति। क्रमान्वये कवि प्रतिभोल्लासितत्वं कवि प्रतिभा विषयत्वं नास्ति, अतः यथासंख्यस्य अलंकारत्वम् एव नास्ति इति रसगंगाधरे प्रतिपादितं वर्तते। किंतु एकस्त्रिधा वससि चेतसि इत्यत्र बहूनां तथा क्रमिकानां निर्देशे कश्चन चमत्कारः सहृदयैः अनुभूयते, अतः चमत्कारित्वम् अस्ति। अतः बहूनां पदार्थानां तथान्वये सति यथासंख्यस्य अलंकारत्वं स्वीकर्तुं शक्यते इति प्रतिपादितम् अस्ति। अतः सहृदयाः एव प्रमाणानि। तत्र वाग्देवतावतारः मम्मटः एवं वदति। नागेश भट्टः अपि मम्मटं समर्थयते यत् व्यस्तानां प्रयोगे यथा काव्य प्रकाश कृता दत्तम् उदाहरणं, तो व्यस्तानां प्रयोगे तत्रापि अनेकेषां प्रयोगे कश्चन चमत्कारः अनुभूतः भवति। अतः यथासंख्यस्य अलंकारता स्वीकरणीया। एतदेव एतादृशमेव विचारं मनसि कृत्य मन्ये वाग्देवतावतारः यथासंख्यस्य अलंकारत्वं स्वीकृतवान् एवं रमणीयत्वं चमत्कारजनकत्वं यस्मिन् क्रमिक पदार्थान्वये भवति तत्र अलंकारत्वम् इति अर्थः पर्यवसन्नः भवति। एवं अद्य अलंकारद्वयं विचारितम्। अद्य एतावदेव।